ओम नमो भगवते वासुदेवाय। अथ तृतीयो अध्यायः। अर्जुन उवाच, जायसे चेत् कर्मणस्ते मता बुद्धिर्जनार्दन, तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणैव वाक्येन बुद्धिं मोहयसीव मे, तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्री भगवान वाच, लोकेस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ, ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां। न कर्मणामनारम्भान् नैष्कर्म्यं पुरुषो स्नुते, न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्यकर्मकृत्, कार्यते यवशः कर्म सर्व प्रकृतिजैर्गुणे। कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन्, इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन, कर्मेन्द्रिये कर्मयोगम् असक्ता स विशिष्यते। नियतं कुरु कर्म त्वं कर्म जायो ह्यकर्मणा, शरीरयात्रा पीचते न प्रसिद्धे अकर्मणा। यज्ञार्थात् कर्मणो न्यत्र लोकोऽयं कर्मबन्धना, तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचरा। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति, अनेन प्रश्नविष्यध्वम् एषवोऽस्त्विष्टकामधु, देवान् भावयतानेन ते देवा भावयन्तु वा, परस्परं भावयन्ता श्रेय परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ति यज्ञभाविता, तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्ति स्तेन एव सा। यज्ञशिष्टासि न सन्ता मुच्यन्ते सर्वकविषे, भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणा। अन्नाद्भवन्ति भूतानि पर्जन्यात् अन्नसम्भवा, यज्ञाद्भवति पर्जन्यो यज्ञकर्मसमुद्भवा। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्,
तस्मात् सर्वगतं ब्रह्मा नित्यं यज्ञे प्रतिष्ठितं एवं प्रवर्तितं चक्रं नानुवर्तयति हया। अघायुरिन्द्रिया रामो मोघं पार्थ सजीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवा आत्मन्येव च सन्तुष्टा तस्य कार्यं न वेद्यते नैव तस्या कृतेनार्था नाकृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रया तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मणेव हि संसिद्धिम् आस्थिता जनकादया लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्षि यद्यदाचरति श्रेष्ठा तत्तदेवेतरो जना स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्तेव च कर्मणि यदि ह्यं न वर्तेयं जातु कर्मण्यतन्द्रिता मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशा उत्सिदेयोरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्याम् इमा प्रजा सक्ता कर्माण्य विद्वांसा यथा कुर्वन्ति भारता कुर्यात् विद्वांस्तथा सक्ता चिकीर्षु लोकसङ्ग्रहम् न बुद्धि भेदं जनये अज्ञान कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशा अहंकार विमूढात्मा कर्ताहं इति मन्यते त्वत्त्ववित्तो महाबाहो गुणकर्मा विभागयो गुणागुणेषु वर्तन्ता इति मत्वा न सज्जते प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नाविदो मन्दान् कृत्स्नविन्ना विचालये मयि सर्वाणि कर्माणि सन्न्यस्यध्यात्मचेतसा निराशी निर्ममो भूत्वा
युद्धस्व विगत ज्वरा ये मे मतम इदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो न सुयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्ता नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्ता विद्धि नष्टान चेतसा सदृशं चेष्टते स्वस्य प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्नवसमागच्छे तो यस्य परिपन्थिनां श्रेयान् स्वधर्मो विगुणा परधर्मात् स्वनोष्ठिता स्वधर्मे निधनं श्रेयो परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेया बलादिव नियोजिता श्री भगवान उवाच काम एष क्रोध एष रजो गुण समुद्भवा महासनो महापाप्मा विद्येनम् इह वेरुणम् धूमेना व्रह्यते वह्नि यथा दर्शो मलेन च यथोल्बे नावृत गर्भ तथा तेनेदमावृतम् आवृतम् ज्ञानमे तेन ज्ञानिनो नित्यवेरुणा कामरूपेण कुन्तेया दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धि अस्याधिष्ठानमुच्यते एतेर्विमोहयत्तेष ज्ञानमावृत्य देहिनम् तस्मात् त्वम् इन्द्रियाण्यादो नियम्य भरतर्षभा पाप्मानं प्रजहीयेनम् ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहो इन्द्रियेभ्यो परं मनः मनसस्तु परा बुद्धि यो बुद्धे परतस्तु सा एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुराशदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः।